ॐ नमो भगवते श्रीरमणाय। ॐ श्री गणपतिमुने नमः। ॐ श्री उमायै नमः। उमासहस्रं चतुर्थं शतकं त्रयोदशस्तबकः कटाक्षः त्रिष्टुप्विशेषा उपजातिवृत्तम्। भवाम्बुधिं तारयताद्भवन्तं हासोद्भुतकुञ्जरवक्त्रमातुः यो हन्ति बिम्बाधरलङ्घनेऽपि व्यक्तालसत्त्वो हरितां तमांसि सक्तः सदा चन्द्रकलाकलापे सर्वेषु भूतेषु दयां दधानः गौरीकटाक्षो रमणो मुनिर्वा अधीयमज्ञानमपाकरोतु। कुपावलोको नगकन्यकायाः करोतु मे निर्मलमन्तरङ्गं येनाङ्कितः शङ्कर एकतत्त्वं विश्वं लुलोके जगते जगौ च। काळीकटाक्षो वचनानि मह्यं ददातु मोजा मदमोचनानि यत्पातपूतं रघुवंशकारं नराकृतिं प्राहु रजस्य नारीम्। युष्माकमज्ञावितनोतु वाणी मेनीदृगेशा गिरिशस्य योषा यस्याः कटाक्षस्य विसारिवीर्यं गिरामयं मे विविधो विलासः। नगात्मजायाः कर्णोर्मिशाली दुर्गन्धसन्तान धुनीप्रवाहः भीष्मेण तप्तान् भवनामकेन ग्रीष्मेण युष्मां शिशिरी करोतु। अजस्रमार्द्रा दयान्तरङ्गे यथा भवो निम्नगयोत्तमाङ्गे सन्तापशान्तिं भवसुन्दरी मे करोतु शीतेन विलोकितेन। पुण्या सदापीश्वर एव सक्ता पतिव्रता साम्य मितातवीक्षा कूलाचलाधीश्वरकन्यके मे संहारमंहो विततेर्विधत्ताम्। शर्वस्य रामे नियमेन हीना श्यामा तवेक्षा गणिकाङ्गनेव नीचेऽपि मध्ये निपतत्यनर्घा बिभर्तिना षोडशयः सुवर्णान्। पद्मायताक्षी क्षितिदारिकन्ये कटाक्षनामा तव कालसर्पः यं सन्दसज्जेष जगत्समस्तं विस्मृत्य चाहो न दधाति मोहम्। ईषद्विषा शैलमहेन्द्रकन्ये करोति मैत्रीं विषमायुधेन प्रभाषते पात किनश्च पक्षे कुतः कटाक्षो न तवाम्बमुग्धः। कुपान्वितः कर्ण समीपचारी श्रीमान् सदा पुण्यजनानुकूलः साम्यं करुणामधिपस्य शम्भोः प्राणप्रियेते भजते कटाक्षः। कर्णान्तिकस्थोऽपि न धर्मवैरी कृष्णोऽपि मातन्न कुलन्न पाति शीतोऽपि सन्दीपयति स्मराग्निं हरस्य ते शैलसुते कटाक्षः। अयं कटाक्षस्तव तोयवाहः कारुण्यकाले परिजृम्भमाणः गुहेषु लीनान् सुखिनो विहाय निराश्रयान् सिञ्चति विश्वमातः। कस्यापि वाचा वपुषा बलेन समस्य सर्वैरपि यन्निदेशाः अम्भोधिवेला स्वपि न स्खलन्ति शम्भोः प्रियेयं तव दृक्प्रसादः। द्वारेषु तेषां विचरन्ति शूरा सौधेषु सारङ्गदृशस्तरुण्यः प्रगल्भवाचः कवयः सभासु शर्वाणि ते येषु कृपाकटाक्षः। यत्राम्बते कोऽपि कटाक्षलेश सदुज्जयः सङ्गर सीम्निशूरः पूर्वं दिवं पूरयति द्विषद्भिस्ततो यशोभिर्भुव बिन्दुगौरैः। यन्तारकाकान्तकलापकान्ति न लोकसे कोऽपि न लोकदेतं यं लोकसेदेन विलोकितोऽपि श्रियं समृद्धां समुपैति लोकः। सुधां हसन्ती मधुचाक्षिपन्ती यशो हरन्ती वनिताधरस्य परिष्करोच्यस्य कवित्वधारा मुखं हर प्रेयसि लोकसेयम्। सर्वेन्द्रियानन्दकरी पुरन्ध्री विद्यानवद्या विपुला च लक्ष्मीः इयन्त्रिरत्नी पुरुषस्य यस्य दुर्गे त्वया दृष्टमिमन्तु विद्मः। मुधा क्षिपस्य दृशुते कटाक्षान् कैलासकान्तारमहीरुहेषु इतः किरेशत्तव नास्ति हानिः सिद्ध्यत्यभीष्टं चमसस्तमस्य। शीताचलाधीश कुमारि शीतसंरक्षणे संश्रितमानवानां दुर्धर्ष दुष्टासुरमर्दनेषु नितान्तमुष्णः स तवावलोकः। रुषा समेतं विदधाति नाशं करोति पोषं कृपया सनाथम् अम्बौषधस्येव तवेक्षितस्य योगस्य भेदेन गुणस्य भेदः। नाशाय तुल्यो धतकामलोभ क्रोधत्रिदोषस्य भवामयस्य शिवप्रिये वीक्षितभेषजन्ते क्रीणानि भक्त्या वदभो कियत्या। अभिष्टुतां चारणसिद्धसङ्घैः त्रिष्टुविशेषा अपि मभ्यसूनोः कृपाकटाक्षैर्विनतात् पुनानां कपर्दिनः सम्मदयन्तु कान्ताम्। इति श्रीभगवन्महर्षि रमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कुतावुमासहस्रे त्रयोदशस्तवकः कटाक्षस्तवकः समाप्तः।